को वेद गो गोपशिशुकः शैलम् उत्पाटयेतीति असंभवः। हम्म। अर्थनिष्पत्तेः असंभाव्यत्ववर्णनम् असंभवः। अर्थनिष्पत्तेः इत्यस्य अर्थः कः? कार्यनिष्पत्तेः। कार्यनिष्पत्तेः यत्र क्वचित् असंभाव्यत्वम् उपवर्ण्यते तत्र असंभवालङ्कारः। एतत् कर्तुम् असंभवः एव इति यदि उपवर्ण्यते तर्हि असंभवालङ्कारः भवति। को वेद गोपशिशुकः शैलम् उत्पाटयेतीति। गोपशिशुकः कृष्णः। कृष्णः गोवर्धनपर्वतम् उद्धरति। गोवर्धनपर्वतम् उत्पाटयेत् उन्मूलयेत् इति को वेद? कः जानाति? इति बालकेन शैल उत्पाटनस्य असंभाव्यत्ववर्णनात् अत्र असंभवालङ्कारः। कः जानाति इति उक्तम्। The description of the inconceivability of a thing that has actually come to pass is asambhava alankara. Whoever knew that the cowboy would lift the mountain? This is the example. The fact that a cowboy lifted, arthat uprooted the Govardhana Parvata is inconceivable. It is not conceivable. Nobody can agree with them. So it is inconceivable and hence it is asambhava alankara. असंभवस्य अपरम उदाहरणम् एवं वर्तते। अयं वारामेको निलय इति रत्नाकर इति श्रितोऽस्माभिस्तृष्णा तरलितमनोभिर्जलनिधिः क एवं जानीते निजकरपुटीकोटरगतं क्षणादीनं तां यत् तिमि तिमि मकरं तिमि मकरं मकरम अपास्यति मुनिः। अयं वाराम् एकः निलयः इति रत्नाकर इति श्रितः अस्माभिः तृष्णा तरलितमनोभिः जलनिधिः क एवं जानीते निजकरपुटीकोटरगतं क्षणादीनं ताम्यत् तिमिमकरम् अपश्यति आपास्यति मुनिः। अत्र अगस्त्यस्य वर्णनं क्रियते। मुनिः किं कृतवान्? यदा अगस्त्यमुनिः किं कृतवान्? एकस्मिन् चुलकीकृत्य अगस्त्यः समुद्रं पीतवान्। यद्यपि समुद्रस्य पानम् असम्भवः, एवञ्च असम्भाव्यत्ववर्णनात् अत्र असम्भवालङ्कारः। तदेव उच्यते अयं वाराम् एकः निलयः। वाराम् एकः निलयः। वाराम् निधिः नाम किम्? वाराम् इत्यस्य जलनिधिः इत्यर्थः। जलनिधिः इत्यर्थः। वाराम् निधिः अर्थात् जलनिधिः कः? समुद्रः। समुद्रं वाराम् एकः निलयः रत्नाकर इति। अयं रत्नाकरः इति अस्माभिः तृष्णातरलितमनोभिः जलनिधिः श्रितः। वयं समुद्रं प्रति गतवन्तः। कुतः? अत्र यथेच्छं जलम् उपलभ्यते, रत्नानि उपलभ्यन्ते इति वयं पुनः महता प्रयत्नेन समुद्रस्य समीपं वयं गताः। परन्तु अयम् अगस्त्यः मुनिः आगतः अत्र चुलकीकृत्य सर्वमपि समुद्रम् आपोषणरीत्या सर्वम् एकदैव पीतवान्। असम्भवः, असम्भाव्यत्ववर्णनम् इति मुनिना समुद्रपानस्य अगस्त्यः एवं पास्यति इति को जानीते इति। अतः इति मुनिना समुद्रपानस्य असम्भाव्यत्ववर्णनात् असम्भवालङ्कारः। अत्र एवं असङ्गत्यलङ्कारः। प्रथमा असङ्गतिः विरुद्धं भिन्नदेशत्वं कार्यहेतोरसङ्गतिः। विरुद्धं भिन्नदेशत्वं कार्यहेतोरसङ्गतिः।
कार्यं कुत्रचित् वर्तते, कारणम् अन्यत्र वर्तते। एकस्मिन् प्रदेशे कार्यं कारणं नास्ति, विरुद्धदेशे वर्तते, अथवा भिन्नदेशे कार्यं कारणम् उभयमपि भिन्नप्रदेशे वर्तते अथवा विरुद्धदेशे वर्तते, अथापि कार्यं समुत्पन्नम् इति यदि उपवर्ण्यते तर्हि अत्र असङ्गत्यलङ्कारः। विषं जलधरे पीतं मूर्छिता पथिकाङ्गनाः इति वर्तते। पथिकाङ्गनाः अर्थात् मार्गमध्ये अङ्गनाः, ललनाः, स्त्रियः गच्छन्ति स्म। झटिति अङ्गनाः मूर्छिताः। मूर्छिताः कुतः? विषपानं कृतं वा? मूर्छार्थं नैव। विषं केन पीतं? विषं जलधरैः पीतं। जलधरः नाम मेघः। मेघैः स्व अन्तः जलं निक्षिप्तवन्तः। विषं नाम जलम् इत्यर्थः, अर्थद्वयं वर्तते। अतः विषं जलधरैः पीतं, जलधरैः मेघैः विषं पीतं। परन्तु कार्यं कुत्र समुत्पन्नं? विषपानेन किं भवति? मूर्छा भवति। मूर्छा कुत्र? मार्गमध्ये गच्छन्त्यः अङ्गनाः मूर्छां प्रापितवत्यः इति उच्यते। मूर्छां गतवत्यः। अन्येन विषं पीतम्, अन्यत्र मूर्छा प्राप्ता इति तयोः कार्यकारणयोः विरुद्धदेशत्वं भिन्नदेशत्वं वर्तते। इदानीं यदि अहं विषं पास्यामि तर्हि ममैव मूर्छा स्यात्, परन्तु विषं जलधरैः पीतं, पति मूर्छिताङ्गनाः। मार्गमध्ये अङ्गनाः गच्छन्ति स्म, मूर्छां गतवत्यः। अत्र कः विशेषः कः? अर्थात् इमाः अङ्गनाः विरहेण तप्ताः। यदा आकाशप्रदेशे मेघः समागतः, अर्थात् वर्षाकालः, वर्षाकाले पतिविरहम् अनुभवत्यः काः स्त्रियः विरहेण मूर्छां गताः इति विरोधपरिहारः एव। अर्थात् कश्चित् कान्ता विरहगुरुणा स्वाधिकारात् प्रमत्तः शापेन अस्तङ्गमितमहिमा वर्षभोग्येन वर्तु यक्षश्चक्रे जनकतनया स्नानपुण्योदकेषु स्निग्धच्छाया तरुषु वसतिं रामगिर्याश्रमेषु। एतदुच्यते किल। कश्चन यक्षः मेघं दृष्ट्वा विरहमनुभूय मेघं प्रार्थयति। अतः विरहिणां वृष्टिकालः, अर्थात् यदा मेघः गगनं प्रति आगच्छति, जलमेघः, जलभरितमेघः यदा गगनमार्गे सञ्चरति, तदानीं विरहिणां मूर्छावस्था भवति इति अर्थः। तदेव उच्यते ययोः कार्यहेतोः कार्यकारणयोः भिन्नदेशत्वं, भिन्नदेश अवस्थानं विरुद्धम् अनुपपन्नं तयोः भिन्नदेशत्ववर्णने असङ्गतिरलङ्कारः। भिन्नदेशत्वं न विरुद्धं तत्र नासङ्गतिः इति भावः। जलधरैः मेघैः विषं पीतं। विषं नाम गरलम् इति एकः अर्थः, जलम् इति अपरः अर्थः। पथिकाङ्गनाः अर्थात् वियोगशालिन्यः वधूः वध्वौ वध्वः मूर्छिताः इत्यत्र विषपानं कुत्र वर्तते? मेघे वर्तते। तत्कार्यं मूर्छा कुत्र वर्तते? पथिकाङ्गनासु वर्तते इति कार्यकारणयोः विरुद्धभिन्नदेशत्ववर्णनात् असङ्गतिलक्षणसमन्वयः।
पीतजलानां मेघानां अर्थात् जलभरितमेघानां कामोद्दीपकत्वात् पथिकाङ्गनाः मूर्छिताः इति विरोधपरिहारः क्रियते। एवञ्च इयमसङ्गतिः त्रिविधा वर्तते। कार्यहेतोः विरुद्धभिन्नदेशत्वं भिन्नत्वरूपा, एकत्र कर्तव्यस्य अन्यत्र कृतिरूपा, अन्यच्चिकीर्षोः तद्विरुद्धकृतिरूपा च इति असङ्गतिः त्रिविधा। तत्र इदं प्रथमायाः असङ्गतेः उदाहरणम् अस्माभिः इदानीं दत्तम्। When the cause and the effect are described in two different places, which is inconsistent with the usual experience, the figure is asangati alankara. The clouds drank the poison. Poison means visha. Visha means water. And the wives of the travelers fainted. Usually, the person who drinks poison faints. But here, the cause and effect, the drinking of the poison and the fainting are described in two different places. So, that the clouds or the cloud drank visha, poison, and fainting, the fainting, that is in Pathikanganasu. So the different places, and hence it is Asangatya Alankara. The apparent inconsistency is explained away by the fact that fresh clouds inflame passion in the hearts of lovers in separation. There are three kinds of Asangati, of which this is the first variety, what we are already expressed here. Hare Namaha, Sri Krishna Arpanamastu. न इदानीम् आगतवान्, अतीव वृष्टिः अत्र, अन्यत्र उपन्यासार्थं गतवान्, महता प्रयत्नेन आगतवान्. हरे नमः.